तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दतासि त्वमेव केवलं भरतासि त्वमेव सर्वं कलविदं ब्रह्मासि त्वं साक्षादवसि नित्यं ऋचं वच्मि सत्यं वच्मि अवत्वं माम वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजामशेष्यम् अवपश्चातात् अवपुरस्तात् अवतुर्तात् अवदक्षिणातात् अवचोदुर्तात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयो असि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो असि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वयि तिष्ठते सर्वं जगदिदं त्वयि प्लवयसेते सर्वं जगदिदं त्वयि प्रतयेते त्वं भूमिराप नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्तात्रयातीतः कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितो असि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्सुरो गणादि प्रभवम् उचार्यं मरणादितरन्तरम् अनुस्वारः परतरः अधेन्दुलसितः ताररुद्रम् एतवा मनुष्यरूपम् गकारः परमरूपम् अकारः बद्धरूपम् अनुस्वाचन्द्ररूपम् बिन्दरूपरूपम् नारः छन्दानवा सहिता सन्धिः शैषा गणेश विद्या गणकः ऋषिः निचेत्र गायत्री छन्दः श्री महागणपतिर्देवता ओम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कंसुधारिणम् रञ्जावरम्मस्ते बिभ्राणामसगध्वजम् रक्तालम्बोदरं शूर्पाकर्णकं रक्तवाससा रक्तगन्धानुलिप्ताङ्गं पुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणच्युतम् आविर्भूतं च सृष्टाद्यो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं सा योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवर्धपतये नमो नमः।